श्री नवग्रह मंगल स्तोत्र पास्वान् काश्यप गोत्रजो ऋणरुचिः सिंहाधिपोर्कः समित षट्त्रिस्थो दशमः शुभो गुरुशशी शोणीजमित्रं सदा शुक्रार्कीतुरिपो कलिंग विषये शोग्नीश्वरौ देवते मध्ये वरतुलपूर्वदिङ्मुख इनः कुर्यात् सदा मङ्गलम् चन्द्रः कर्कटराशिपः सितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनयाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते षट्सप्ताग्निदशाद्यगः शुभफलो नारिर्बुधार्कप्रियः स्यातां यामुनदेशपर्णसमिधः कुर्यात् सदा मङ्गलम् भौमो याम्यमुखस्त्रिकोणनिलयोऽन्तीश्वरः खारिदः द्विधमो वृश्चिकमेषपोऽस्य सुहृदः सूर्येन्दुजीवः स्मृताः द्योरिः षट्त्रिगणः शुभोऽथ वसुधा स्कन्दौ क्रमाद्देवते भारद्वाजकुलोद्भवः शितिसुतः कुर्यात् सदा मङ्गलम् सौम्यः पीत उदङ्गमुखः समिद्पामार्गोत्रिगोत्रोद्भवो बाणेशान् दिशौ हितो रविसितौ शत्रुः स्मृतः शीतगुः कन्यायुग्मपतिर्दशाष्टमततुः षण्नेत्रगः शोभने देवौ केशवपूरुषौ मगधपः कुर्यात् सदा मङ्गलम् जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोष्वत्थसमिच्च सिन्धुविषयः शक्रो विधिर्देवते सूर्येन्दुक्षितिजप्रियो बुधसितौ शत्रुधनुर्नीनपः सप्ताङ्कद्विसुते हितः सुरगुरुः कुर्यात् सदा मङ्गलम् शुक्रो भार्गवगोत्रजः सितनिभः पूर्वामुखः पञ्चको णस्थोऽस्थोऽतुलगोपतिः खलु महाराष्ट्रेश औदुम्बरी इन्द्राणी मघवासुरौ बुधशनि मित्रे रवीन्दु अरि षट्सप्ताभ्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम् मन्दः पाशिमुखः शमी समिदथो सौराष्ट्रपः काश्यपो नक्रादिद्वयपो हितो बुधसितौ सूर्येन्दुभौमः पराः स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृतशमीरविसुतः कुर्यात् सदा मङ्गलम् राहुर्बर्बरदेशपः तिमिरभो नैऋत्यशूर्पासनो यः पैठीनसि गोत्रजः खलु समी दूर्वामुखं दक्षिणे कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रस्थितः षट्त्रिस्थः शुभदोर्धकाय उदितः कुर्यात् सदा मङ्गलम् केतुजैमिनिगोत्रजः कुशसमित वायव्यकोणे स्थितः चित्राङ्कध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः ब्रह्मादित्रिदशालयः सुरपतिः सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः पलाशसदृशः कुर्यात् सदा मङ्गलम् इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदम् पापघप्रशमं महतसुखकरं सौभाग्यसंवर्धनम् यः प्रातः शृणुयात् पठेदनुदिनं श्रीकालिदासोचितं स्तोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत् श्रीशनिरक्षा स्तोत्रम् श्रीनारद उवाच ध्यात्वा गणपतिं राजा
धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। ॐ अस्य श्री शनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु। सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतं सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। श्रीशनिनाम स्तुतिः। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नोऽपि न भविष्यति। पास्वान् काश्यपगोत्रजो ऋणरुचिः सिंहाधिपोर्कः समित्। षट्त्रिस्थो दशमः शुभो गुरुशशी शोणीजमित्रं सदा। शुक्रार्कीतुरिपुकलिङ्गविषये शोग्नीश्वरौ देवते। मध्ये वरतुलपूर्वदिङ्मुख इनः कुर्यात् सदा मङ्गलम्। चन्द्रः कर्कटराशिपः सितरुचिः स्वच्छोत्रिगोत्रोद्भवो। वहनयाशा चतुरस्रवारुणमुखस्त्वापः शिवा देवते। षट्सप्ताग्निदशाद्यगः शुभफलो नारिर्बुधार्कप्रियः। स्यातां यामुनदेशपर्णसमिधः कुर्यात् सदा मङ्गलम्। भौमो याम्यमुखस्त्रिकोणनिलयोऽवन्तीश्वरः खारिदः। द्विधमो वृश्चिकमेषपोऽस्य सुहृदः सूर्येन्दुजीवः स्मृताः। द्योरिः षट्त्रिगणः शुभोऽथ वसुधा स्कन्दौ क्रमाद्देवते। भारद्वाजकुलोद्भवः शितिसुतः कुर्यात् सदा मङ्गलम्। सौम्यः पीत उदङ्गमुखः समिद्पामार्गोत्रिगोत्रोद्भवो। बाणेशान दिशौ हितो रविसितौ शत्रुः स्मृतः शीतगुः। कन्यायुग्मपतिर्दशाष्टमततुः षण्नेत्रगः शोभने। देवौ केशवपूरुषौ मगधपः कुर्यात् सदा मङ्गलम्। जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः। पीतोऽश्वत्थसमिच्च सिन्धुविषयः शक्रो विधिर्देवते। सूर्येन्दुक्षितिजप्रियो बुधसितौ शत्रुधनुर्नीनपः। सप्ताङ्कद्विसुते हितः सुरगुरुः कुर्यात् सदा मङ्गलम्। शुक्रो भार्गवगोत्रजः सितनिभः पूर्वामुखः पञ्चको।
णस्थोस्थोतुलगोपतिः खलु महाराष्ट्रेश औदुम्बरी इन्द्राणी मघवासुरौ बुधशनि मित्रे रवीन्दु अरी षट्सप्ताभ्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम् मन्दः पाशिमुखः शमी समिदथो सौराष्ट्रपः काश्यपो नक्रादिद्वयपोहितो बुधसितौ सूर्येन्दुभौमः पराः स्थानं पश्चिमदिक् प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृतशमी रविसुतः कुर्यात् सदा मङ्गलम् राहुर्बर्बरदेशपहतिमिरभो नैऋत्यशूर्पासनो यः पैठीनसि गोत्रजः खलु समी दूर्वामुखं दक्षिणे कालः प्रत्यधिदेवतास्त्वधिसुरः सोरिचन्द्रस्थितः षट्त्रिस्थः शुभदोर्धकाय उदितः कुर्यात् सदा मङ्गलम् केतुजैमिनि गोत्रजः कुशसमित वायव्यकोणे स्थितः चित्राङ्कध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः ब्रह्मादित्रिदशालयः सुरपतिः सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः पलाशसदृशः कुर्यात् सदा मङ्गलम् इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदम् पापघप्रशमं महत सुखकरं सौभाग्यसंवर्धनम् यः प्रातः शृणुयात् पठेदनुदिनं श्रीकालिदासोचितं स्तोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत्। श्रीशनिरक्षा स्तोत्रम्। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम् ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोगः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतं सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। श्रीशनिनाम स्तुतिः। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मदीयं तु भयं तस्य स्वप्नोऽपि न भविष्यति। पास्वान् काश्यपगोत्रजो ऋणरुचिः सिंहाधिपोऽर्कः समित्
षट्त्रिस्थो दशमः शुभो गुरुशशी शोणीजमित्रं सदा शुक्रार्कीतुरिपो कलिङ्गविषये शोग्नीश्वरौ देवते मध्ये वरतुलपूर्वदिङ्मुख इनः कुर्यात् सदा मङ्गलम् चन्द्रः कर्कटराशिपः सितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनयाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते षट्सप्ताग्निदशाद्यगः शुभफलो नारिर्बुधार्कप्रियः स्यातां यामुनदेशपर्णसमिधः कुर्यात् सदा मङ्गलम् भौमो याम्यमुखस्त्रिकोणनिलयोऽन्तीश्वरः खारिदः द्विधमो वृश्चिकमेषपोऽस्य सुहृदः सूर्येन्दुजीवः स्मृताः द्योरिः षट्त्रिगणः शुभोऽथ वसुधा स्कन्दौ क्रमाद्देवते भारद्वाजकुलोद्भवः शितिसुतः कुर्यात् सदा मङ्गलम् सौम्यः पीत उदङ्गमुखः समिद्पामार्गोत्रिगोत्रोद्भवो बाणेशान् दिशौ हितो रविसितौ शत्रुः स्मृतः शीतगुः कन्यायुग्मपतिर्दशाष्टमततुः षण्नेत्रगः शोभने देवौ केशवपूरुषौ मगधपः कुर्यात् सदा मङ्गलम् जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोष्वत्थसमिच्च सिन्धुविषयः शक्रो विधिर्देवते सूर्येन्दुक्षितिजप्रियो बुधसितौ शत्रुधनुर्नीनपः सप्ताङ्कद्विसुते हितः सुरगुरुः कुर्यात् सदा मङ्गलम् शुक्रो भार्गवगोत्रजः सितनिभः पूर्वामुखः पञ्चको णस्थोऽस्थोऽतुलगोपतिः खलु महाराष्ट्रेश औदुम्बरी इन्द्राणी मघवासुरौ बुधशनि मित्रे रवीन्दु अरी षट्सप्ताभ्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम् मन्दः पाशिमुखः शमी समिदथो सौराष्ट्रपः काश्यपो नक्रादिद्वयपो हितो बुधसितौ सूर्येन्दुभौमः पराः स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृतशमीरविसुतः कुर्यात् सदा मङ्गलम् राहुर्बर्बरदेशपहतिमिरभो नैऋत्यशूर्पासनो यः पैठीनसि गोत्रजः खलु समी दूर्वामुखं दक्षिणे कालः प्रत्यधिदेवतास्त्वधिसुरः सोरिचन्द्रस्थितः षट्त्रिस्थः शुभदोर्धकाय उदितः कुर्यात् सदा मङ्गलम् केतुजैमिनिगोत्रजः कुशसमित वायव्यकोणे स्थितः चित्राङ्कध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः ब्रह्मादित्रिदशालयः सुरपतिः सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः पलाशसदृशः कुर्यात् सदा मङ्गलम् इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदम् पापघप्रशमं महत सुखकरं सौभाग्यसंवर्धनम् यः प्रातः शृणुयात् पठेदनुदिनं श्रीकालिदासोचितं स्तोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत्। श्रीशनिरक्षास्तोत्रम् श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम् ॐ अस्य श्रीशनिस्तवराजस्य
सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोगः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतोरविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतं सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। श्रीशनिनाम स्तुतिः। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मदीयं तु भयं तस्य स्वप्नोऽपि न भविष्यति। पास्वान् काश्यपगोत्रजो ऋणरुचिः सिंहाधिपोर्कः समित् षट्त्रिस्थो दशमः शुभो गुरुशशी शोणीजमित्रं सदा शुक्रार्कीतुरिपो कलिङ्गविषये शोग्नीश्वरौ देवते मध्ये वरतुलपूर्वदिङ्मुख इनः कुर्यात् सदा मङ्गलम्। चन्द्रः कर्कटराशिपः सितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनयाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते षट्सप्ताग्निदशाद्यगः शुभफलो नारिर्बुधार्कप्रियः स्यातां यामुनदेशपर्णसमिधः कुर्यात् सदा मङ्गलम्। भौमो याम्यमुखस्त्रिकोणनिलयोऽन्तीश्वरः खारिदः द्विधमो वृश्चिकमेषपोऽस्य सुहृदः सूर्येन्दुजीवः स्मृताः गौरिः षट्त्रिगणः शुभोऽथ वसुधा स्कन्दौ क्रमाद्देवते भारद्वाजकुलोद्भवः शितिसुतः कुर्यात् सदा मङ्गलम्। सौम्यः पीत उदङ्गमुखः समिद्पामार्गोत्रिगोत्रोद्भवो बाणेशान् दिशौ हितो रविसितौ शत्रुः स्मृतः शीतगुः कन्यायुग्मपतिर्दशाष्टमततुः षण्नेत्रगः शोभने देवौ केशवपूरुषौ मगधपः कुर्यात् सदा मङ्गलम्। जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोऽश्वत्थसमिच्च सिन्धुविषयः शक्रो विधिर्देवते सूर्येन्दुक्षितिजप्रियो बुधसितौ शत्रुधनुर्नीनपः सप्ताङ्कद्विसुते हितः सुरगुरुः कुर्यात् सदा मङ्गलम्। शुक्रो भार्गवगोत्रजः सितनिभः पूर्वामुखः पञ्चको णस्थोऽस्थोऽतुलगोपतिः खलु महाराष्ट्रेश औदुम्बरी इन्द्राणी मघवासुरौ बुधशनि मित्रे रवीन्दु अरि
षट्सप्ताभ्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम् मन्दः पाशिमुखः शमी समिदथो सौराष्ट्रपः काश्यपो नक्रादिद्वयपो हितो बुधसितौ सूर्येन्दुभौमः पराः स्थानं पश्चिमदिक् प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृतशमीरविसुतः कुर्यात् सदा मङ्गलम् राहुर्बर्बरदेशपहतिमिरभो नैऋत्यशूर्पासनो यः पैठीनसि गोत्रजः खलु समी दूर्वामुखं दक्षिणे कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रस्थितः षट्त्रिस्थः शुभदोर्धकाय उदितः कुर्यात् सदा मङ्गलम् केतुजैमिनि गोत्रजः कुशसमित वायव्यकोणे स्थितः चित्राङ्कध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः ब्रह्मादित्रिदशालयः सुरपतिः सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः पलाशसदृशः कुर्यात् सदा मङ्गलम् इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदं पापघप्रशमं महत सुखकरं सौभाग्यसंवर्धनं यः प्रातः शृणुयात् पठेदनुदिनं श्रीकालिदासोचितं स्तोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत् श्रीशनिरक्षास्तोत्रम् श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम् ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोगः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतोरविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतं सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः श्रीशनिनाम स्तुतिः क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मदीयं तु भयं तस्य स्वप्नोऽपि न भविष्यति पास्वान् काश्यपगोत्रजो ऋणरुचिः सिंहाधिपोऽर्कः समित षट्त्रिस्थो दशमः शुभो गुरुशशी शोणीजमित्रं सदा शुक्रार्कीतुरिपो कलिङ्गविषये शोग्नीश्वरौ देवते
मध्ये वर्तुलपूर्वदिङ्मुख इनः कुर्यात् सदा मङ्गलम्। चन्द्रः कर्कटराशिपः सितरुचिः स्वच्छोत्रिगोत्रोद्भवो वह्नयाशा चतुरस्रवारुणमुखस्त्वापः शिवा देवते। षट्सप्ताग्निदशाद्यगः शुभफलो नारिर्बुधार्कप्रियः स्यातां यामुनदेशपर्णसमिधः कुर्यात् सदा मङ्गलम्। भौमो याम्यमुखस्त्रिकोणनिलयोऽन्तीश्वरः खारिदः द्विधमो वृश्चिकमेषपोऽस्य सुहृदः सूर्येन्दुजीवः स्मृताः। द्योरिः षट्त्रिगणः शुभोऽथवा सुधा स्कन्दौ क्रमाद्देवते। भारद्वाजकुलोद्भवः क्षितिसुतः कुर्यात् सदा मङ्गलम्। सौम्यः पीत उदङ्मुखः समिद्पामार्गोत्रिगोत्रोद्भवो बाणेशान् दिशौ हितो रविसितौ शत्रुः स्मृतः शीतगुः। कन्यायुग्मपतिर्दशाष्टमततुः षण्नेत्रगः शोभने देवौ केशवपूरुषौ मगधपः कुर्यात् सदा मङ्गलम्। जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोष्वत्थसमिच्च सिन्धुविषयः शक्रो विधिर्देवते। सूर्येन्दुक्षितिजप्रियो बुधसितौ शत्रुधनुर्नीनपः सप्ताङ्कद्विसुते हितः सुरगुरुः कुर्यात् सदा मङ्गलम्। शुक्रो भार्गवगोत्रजः सितनिभः पूर्वामुखः पञ्चको णस्थोऽस्थोऽतुलगोपतिः खलु महाराष्ट्रेश औदुम्बरी। इन्द्राणी मघवासुरौ बुधशनि मित्रे रवीन्दु अरि। षट्सप्ताभ्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम्। मन्दः पाशिमुखः शमी समिदथो सौराष्ट्रपः काश्यपो नक्रादिद्वयपो हितो बुधसितौ सूर्येन्दुभौमः पराः। स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुस्यासनः। षट्त्रिस्थः शुभकृतशमीरविसुतः कुर्यात् सदा मङ्गलम्। राहुर्बर्बरदेशपः तिमिरभो नैऋत्यशूर्पासनो यः पैठीनसि गोत्रजः खलु समी दूर्वामुखं दक्षिणे। कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रस्थितः षट्त्रिस्थः शुभदोर्धकाय उदितः कुर्यात् सदा मङ्गलम्। केतुजैमिनि गोत्रजः कुशसमित वायव्यकोणे स्थितः चित्राङ्कध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः। ब्रह्मादित्रिदशालयः सुरपतिः सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः पलाशसदृशः कुर्यात् सदा मङ्गलम्। इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदम् पापघप्रशमं महतसुखकरं सौभाग्यसंवर्धनम्। यः प्रातः शृणुयात् पठेदनुदिनं श्रीकालिदासोचितं स्तोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत्। श्रीशनिरक्षास्तोत्रम्। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोगः
शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतं सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। श्रीशनिनामस्तुतिः क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहं मदीयं तु भयं तस्य स्वप्नोऽपि न भविष्यति। पास्वान् काश्यपगोत्रजो ऋणरुचिः सिंहाधिपोर्कः समित् षट्त्रिस्थो दशमः शुभो गुरुशशी शोणीजमित्रं सदा शुक्रार्कीतुरिपुकलिङ्गविषये शोग्नीश्वरौ देवते मध्ये वरतुलपूर्वदिङ्मुख इनः कुर्यात् सदा मङ्गलम्। चन्द्रः कर्कटराशिपः सितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनयाशा चतुरस्रवारुणमुखस्त्वापः शिवा देवते षट्सप्ताग्निदशाद्यगः शुभफलो नारिर्बुधार्कप्रियः स्यातां यामुनदेशपर्णसमिधः कुर्यात् सदा मङ्गलम्। भौमो याम्यमुखस्त्रिकोणनिलयोऽन्तीश्वरः खारिदः द्विधमो वृश्चिकमेषपोऽस्य सुहृदः सूर्येन्दुजीवः स्मृताः द्योरिः षट्त्रिगणः शुभोऽथवा सुधा स्कन्दौ क्रमाद्देवते भारद्वाजकुलोद्भवः शितिसुतः कुर्यात् सदा मङ्गलम्। सौम्यः पीत उदङ्गमुखः समिद्पामार्गोत्रिगोत्रोद्भवो बाणेशान् दिशौ हितो रविसितौ शत्रुः स्मृतः शीतगुः कन्यायुग्मपतिर्दशाष्टमततुः षण्नेत्रगः शोभने देवौ केशवपूरुषौ मगधपः कुर्यात् सदा मङ्गलम्। जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोष्वत्थसमिच्च सिन्धुविषयः शक्रो विधिर्देवते सूर्येन्दुक्षितिजप्रियो बुधसितौ शत्रुधनुर्नीनपः सप्ताङ्कद्विसुते हितः सुरगुरुः कुर्यात् सदा मङ्गलम्। शुक्रो भार्गवगोत्रजः सितनिभः पूर्वामुखः पञ्चको णस्थोऽस्थोऽतुलगोपतिः खलु महाराष्ट्रेश औदुम्बरी इन्द्राणी मघवासुरौ बुधशनि मित्रे रवीन्दु अरि षट्सप्ताभ्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम्। मन्दः पाशिमुखः शमी समिदथो सौराष्ट्रपः काश्यपो
नक्रादिद्वयपोहितो बुधसितौ सूर्येन्दुभौमः पराः स्थानं पश्चिमदिक् प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृतशमीरविसुतः कुर्यात् सदा मङ्गलम् राहुर्बर्बरदेशपहतिमिरभो नैऋत्यशूर्पासनो यः पैठीनसि गोत्रजः खलु समी दूर्वामुखं दक्षिणे कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रस्थितः षट्त्रिस्थः शुभदोर्धकाय उदितः कुर्यात् सदा मङ्गलम् केतुजैमिनि गोत्रजः कुशसमित वायव्यकोणे स्थितः चित्राङ्कध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः ब्रह्मादित्रिदशालयः सुरपतिः सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः पलाशसदृशः कुर्यात् सदा मङ्गलम् इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदम् पापघप्रशमं महतसुखकरं सौभाग्यसंवर्धनम् यः प्रातः शृणुयात् पठेदनुदिनं श्रीकालिदासोचितं स्तोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत् श्रीशनिरक्षा स्तोत्रम् श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम् ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोगः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतं सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः श्रीशनिनाम स्तुतिः क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मदीयं तु भयं तस्य स्वप्नोऽपि न भविष्यति पास्वान् काश्यपगोत्रजो ऋणरुचिः सिंहाधिपोर्कः समित् षट्त्रिस्थो दशमः शुभो गुरुशशी शोणीजमित्रं सदा शुक्रार्कीतुरिपुकलिङ्गविषये शोग्नीश्वरौ देवते मध्ये वरतुलपूर्वदिङ्मुख इनः कुर्यात् सदा मङ्गलम् चन्द्रः कर्कटराशिपः सितरुचिः स्वच्छोत्रिगोत्रोद्भवो
वहनयाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते षट्सप्ताग्निदशाद्यगः शुभफलो नारिर्बुधार्कप्रियः स्यातां यामुनदेशपर्णसमिधः कुर्यात् सदा मङ्गलम् भौमो याम्यमुखस्त्रिकोणनिलयो वन्तीश्वरः खारिदः द्विधमो वृश्चिकमेषपोऽस्य सुहृदः सूर्येन्दुजीवः स्मृताः द्योरिः षट्त्रिगणः शुभोऽथवा सुधा स्कन्दौ क्रमाद्देवते भारद्वाजकुलोद्भवः शितिसुतः कुर्यात् सदा मङ्गलम् सौम्यः पीत उदङ्गमुखः समिद्पामार्गोत्रिगोत्रोद्भवो बाणेशान दिशौ हितो रविसितौ शत्रुः स्मृतः शीतगुः कन्यायुग्मपतिर्दशाष्टमततुः षण्नेत्रगः शोभने देवौ केशवपूरुषौ मगधपः कुर्यात् सदा मङ्गलम् जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोष्वत्थसमिच्च सिन्धुविषयः शक्रो विधिर्देवते सूर्येन्दुक्षितिजप्रियो बुधसितौ शत्रुधनुर्नीनपः सप्ताङ्कद्विसुते हितः सुरगुरुः कुर्यात् सदा मङ्गलम् शुक्रो भार्गवगोत्रजः सितनिभः पूर्वामुखः पञ्चको णस्थोऽस्थोऽतुलगोपतिः खलु महाराष्ट्रेश औदुम्बरी इन्द्राणी मघवासुरौ बुधशनि मित्रे रवीन्दु अरी षट्सप्ताभ्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम् मन्दः पाशिमुखः शमी समिदथो सौराष्ट्रपः काश्यपो नक्रादिद्वयपो हितो बुधसितौ सूर्येन्दुभौमः पराः स्थानं पश्चिमदिक्प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभकृतशमीरविसुतः कुर्यात् सदा मङ्गलम् राहुर्बर्बरदेशपहतिमिरभो नैऋत्यशूर्पासनो यः पैठीनसि गोत्रजः खलु समी दूर्वामुखं दक्षिणे कालः प्रत्यधिदेवतास्त्वधिसुरः सोरिचन्द्रस्थितः षट्त्रिस्थः शुभदोर्धकाय उदितः कुर्यात् सदा मङ्गलम् केतुजैमिनि गोत्रजः कुशसमित वायव्यकोणे स्थितः चित्राङ्कध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः ब्रह्मादित्रिदशालयः सुरपतिः सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः पलाशसदृशः कुर्यात् सदा मङ्गलम् इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदम् पापघप्रशमं महत सुखकरं सौभाग्यसंवर्धनम् यः प्रातः शृणुयात् पठेदनुदिनं श्रीकालिदासोचितं स्तोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत् श्रीशनिरक्षा स्तोत्रम् श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम् ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोगः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठ निभः श्रुति
घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतं सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। श्रीशनिनाम स्तुतिः। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मदीयं तु भयं तस्य स्वप्नोऽपि न भविष्यति।